श्रीगुरुभ्यो नमः। हरिः ओम्। श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। यदग्ने आकूतिमग्निम् आकूतिमित्याकूतिम् अग्निम् प्रयुजम् प्रयुजग्निः स्वाहा प्रयुजमिति प्रयुजम् स्वाहा मनः मेधा मेधामग्निम् अग्निम् प्रयुजम् प्रयुजग्निः स्वाहा प्रयुजमिति प्रयुजम् स्वाहा वाचः चित्तम् विज्ञातम् विज्ञातमग्निम् विज्ञातमिति विज्ञातम् अग्निम् प्रयुजम् प्रयुजग्निः स्वाहा प्रयुजमिति प्रयुजम् स्वाहा वाचः वाचो विधृतिम् विधृतिमग्निम् विधृतिमिति विधृतिम् अग्निम् प्रयुजम् प्रयुजग्निः स्वाहा प्रयुजमिति प्रयुजम् स्वाहा प्रजापतये प्रजापतये मनवे प्रजापतय इति प्रजापतये मनवे स्वाहा स्वाहाग्नये अग्नये वैश्वानराय वैश्वानराय स्वाहा स्वाहा विश्वे विश्वे देवस्य देवस्य नेतुः नेतुर्मर्तः मर्तो वृणीत वृणीत सख्यम् सख्यम् विश्वे विश्वे रायः राय इषुध्यसि इषुध्यसि द्युम्नम् द्युम्नम् वृणीत वृणीत पुष्यसे पुष्यसे स्वाहा स्वाहा मासु भित्था भित्था मासु सुरिषः सोदृगम् हस्व हस्व वीडयस्व वीडयस्वसु श्रीतिषु अम्बधिष्णो विष्णु वीरयस्व वीरयस्वाग्निः अग्निश्च चेदम् इदम् करिष्यथः करिष्यथ इति करिष्यथः हस्व देवी देवी पृथिवी पृथिवी स्वस्तये स्वस्तय आसुरी आसुरी माया माया स्वधया स्वधया कृता स्वधयेति स्वधया कृतासि असीत्यसि दुष्टम् देवानाम् देवानामिदम् इदमस्तु अस्तु हव्यम् हव्यमरिष्टा अरिष्टा त्वमुत् उदिः यज्ञे यज्ञे अस्मिन् अस्मिन्नित्यस्मिन् त्रैता त्रैता मुखा मुखान्तप भीषा एषा मा भेदी भेदीति भेदी एतान्ते परि ददामि ददाम्यभित्यै अभित्यामित्यभित्यै ध्रुवन्नः सर्पिरासुतिः ध्रुवन्नयिति ध्रुवन्नः सर्पिरासुतिः प्रत्नः सर्पिरासुतिरिति सर्पिः आसुतिः प्रत्नो होता होता वरेण्यः वरेण्य इति वरेण्यः सहसस्पुत्रः पुत्रो अद्भुतः अद्भुत इत्यद्भुतः परस्य अधिसंवतः संवतो वरान् संवत इति संवतः अवरागो
अभ्या आतर हरेतितर अहमस्मि अस्मितान् साधुम् अवेत्यवमस्याः परावतः परावतो रोहितश्वः परावत इति परावतः रोहितश्व इह रोहितश्व इति रोहित अश्वः इहा गहीति गही पुरेष्यः पुरुप्रियः पुरुप्रियोऽग्रे पुरुप्रिय इति पुरुप्रियः अग्रे त्वम् त्वन्तर परामृधः इति मृधः सेदत्वम् त्वम् मातुः मातुरस्याः उपस्थे उपस्थे विश्वानि उपस्थ इत्युपस्थे विश्वान्यग्ने वयुनानि वयुनानि विद्वान् विद्वानि विद्वान् येनामर्चिषा अर्चिषा मा तपसा तपसाभिषुषुचः शुचोऽन्तः अन्तरस्यागुं शुक्रज्योतिः शुक्रज्योतिर्वि शुक्रज्योतिरिति शुक्रज्योतिः भाहि भाहीति भाहि अन्तरग्ने अग्ने रुचा त्वमुखायै मुखायै सदने सदने स्वे इति स्वे तस्यास्त्वम् हरसा हरसा तपन् जातवेदः जातवेदः शिवः जातवेद इति जातवेदः शिवो भव भवेति भव शिवो भूत्वा भूत्वा मह्यम् मह्यमग्ने अग्नेथो अथो सीद अथो इत्यथो सीद शिवः शिवस्त्वमिति त्वम् शिवाः कृत्वा दिशः सर्वाः स्वायोनिम् योनिमिह आसदः सद इत्यसदः यज्ञे यानि यानि कानि यानि च ते दारूणि दारूणि दध्मसि दध्मसीति दध्मसि तदस्तु तुभ्यम् तुभ्यमित् घृतम् तत् तज्जुषस्व यविष्ठ्येति यविष्ठ्य दत्ति अत्युपजिह्विका उपजिह्विकायत् उपजिह्विकेत्युपजिह्विका भ्रमः भ्रम्रो अतिसर्पति सर्पतीत्यति सर्पति सर्वम् तदस्तु अस्तु ते घृतम् तत् जुषस्व यविष्ठ्येति यविष्ठ्य रात्रिगं रात्रिमप्रयावम् रात्रिगं रात्रिमिति रात्रिम् अप्रयावम् भरन्तः अप्रयावमित्यप्रयावम् भरन्तोऽश्वाय स्वायेव तिष्ठते घासमस्मै अस्मा इत्यस्मै राजस्पोषेण पोषेण समिषामदन्तः दन्तोऽग्ने माते प्रतिवेशाः प्रतिवेशा इति प्रतिवेशाः ऋषामेति ऋषाम पृथिव्याः
हव्याः समिधानम् समिधानमग्निम् समिधानमिति समिधानम् अग्निगौरायः रायस्पोषाय पोषाय बृहते बृहते हवामहे हवामः इति हवामहे इरम् मदम् बृहदुक्थम् इरम् मदमितीरम् मदम् बृहदुक्थम् यजत्रम् बृहदुक्थमिति बृहत् उक्थम् यजत्रम् जेतारम् जेतारमग्निम् अग्निम् पृतनासो पृतनासु सासहिम् सासहिमिति सासहिम् यास्सेनाः सेना अभीत्वरीः अभीत्वरीराव्याधिनीः अभीत्वरीरित्यभि इत्वरीः आव्याधिनीरुगणाः व्याधिनीरित्या व्याधिनीः उगणा उत उदेत्युत स्तेनाः सेना ये ये च चतस्कराः तस्करास्तान् आगस्ते अग्ने अग्नेऽपि अभिदधामि धाम्यास्ये आस्य इत्यास्ये यद्गश्वाभ्याम् मलिम्लोन् मलिम्लोञ्जम्भ्यैः जम्भ्यैस्तस्करान् तस्करागुम् उत उदेत्युत हनोभ्यागस्तेनान् हनोभ्यामिति हनोभ्या स्तेनान् भगवः भगवस्तान् भगवदिति भगवः आगस्त्वम् सुखादितान् सुखादितानि च सुखादितान् ये जनेषु जनेषु मलिम्लवः मलिम्लवस्तेना सह सेनासस्तस्कराः तस्करावने वन इति वने ये कक्षेषु कक्षेष्वघायवः घायवस्तान् घायव इत्यघायवः आगस्ते दधामि दधामि जम्भयो जम्भयोरिति जम्भयोः यो अस्मभ्यम् अस्मभ्यमरादीयात् अस्मभ्यमित्यस्मभ्यम् अरादीयाद्यः यश्च जनः नो द्वेषते द्वेषते जनः जन इति जनः निन्दाद्यः यो अस्मान् अस्मान् दिप्सात् दिप्साच्च सर्वम् सर्वन्तम् अस्मसा कुरु कुर्विति कुरु सदुंशितम् मे संशितमिति संशितम् मे ब्रह्म ब्रह्म सगुंशितम् सदुंशितम् वीर्यम् सगुंशितमिति संशितम् वीर्यम् बलम् बलमिति बलम् सगुंशितम् क्षत्रम् सगुंशितमिति संशितम् क्षत्रम् जिष्णु विष्णु यस्य यस्याहमस्मि अस्मि पुरोहितः पुरोहित इति पुरोहितः उदेशाम् बाहु बाहु अतिरम् बाहु इति बाहु अतिरमुत् वर्चः वर्चमुत् बलम् बलमिति बलम् क्षिणामि ब्रह्मणा मित्रान् अमित्रानुत् नयामि नयामि स्वान् स्वागुम् अहमित्यहम् शानो रुक्मः रुक्मवुर्व्यावी यद्योत् दुर्मर्षम् दुर्वर्षमायुः दुर्मर्षमिति दुर्मर्षम् आयुश्रिये रुचानः रुचान इति रुचानः अग्निरमृतः अमृतो अभवत् भवद्वयोभिः वयोभिर्यत् वयोभिरिति वयः यदेनम् येनन्द्यौ यो
जनयत् सुरेता इति सुरेताः विश्वरूपाणि प्रतिमुञ्चते कविः भद्रं विपदे चतुष्पदे विपद इति द्विपदे चतुष्पद इति चतुःपदे नाकमख्यते अख्यत्सविता वरेण्यो प्रयाणमुषसः प्रयाणमिति प्रयाणम् उषसो राजतीति राजति दोषा सा समनसा विरूपे मनसेति स मनसा विरूपे धापयेते विरूपे इति विरूपे धापयेते शिशुम् धापयेते इति धापयेते शिशुमेकम् एकगुं समीची इति समीची क्षामा रुक्मः अन्तः भाति देवा अग्निं धारयन् द्रविणोदा इति द्रविणः सुपर्ण इति सोपर्णः गरुत्मान् त्रिवृते त्रिवृते शिरो गायत्रं चक्षुः आत्मा सामते वामदेव्यं बृहद्रथन्तरे वामदेव्यमिति वामदेव्यं बृहद्रथन्तरे पक्षौ बृहद्रथन्तरे इति बृहत् रथन्तरे पक्षौ यज्ञयं पुच्छम् छन्दागुंसि छन्दागस्यङ्गानि धिष्णियाः सफायजोगुंषि नामेति नाम सुपर्ण इति सुपर्णः गरुत्मान् दिवं गच्छ सुवः पतेति पत यज्ञमध्वरं विश्वतः परिभूरसि देवेषु गच्छति यास्ते मयो भुवः भुव ऊतयः भुव इति मयः भुवः ऊतयः सन्ति दाशुषे इति दाशुषे आभिर्नः नोविता भवेति भव अग्निर्मूर्धा भुवः इति भुवः अन्नः सोमया धामानि धामानि अचित्तीयत् चक्रमादैव्ये जने दीनैर्दक्षैः प्रभूति पुरुषत्वता प्रभूति पुरुषत्वतेति पुरुषत्वता
सवितर्मानुषेषु च सवितः सवितर्मानुषेषु मानुषेषु च त्वं त्वन्नः नो अत्र सुवतात् अनागसः अनागस इत्यनागसः चोदयित्री सोनृतानां चेतन्ति सुमतीनामिति सुमतीना यज्ञं दधे सरस्वती सरस्वतीति सरस्वती रवि कन्या चित्रायुः चित्रायुः सरस्वती चित्रायुरिति चित्र आयुः सरस्वती वीरपत्नी वीरपत्नी धियम् वीरपत्नीति वीरपत्नी धियम् धात् धादिति धात् नाभिरच्छिद्रम् अच्छिद्रगं शरणगं सजोषाः दोषादुराधर्षम् सजोषा इति स जोषाः आधर्षं गृह्णते आधर्षमिति दुः आधर्षम् गृह्णते शर्म शर्म यगुंसत् यगुंसदिति यगुंसत् पूषागाः अनु अन्वेतो हेतुनः पूषा पूषा रक्षतु रक्षत्वर्वतः अर्वत इत्यर्वतः पूषा वाजम् वाजगुं सनोतु सनोतु नः इति नः शुक्रन्ते अन्यत् अन्यद्यजतम् जतन्ते अन्यत् अन्यद्विषुरूपे विषुरूपे अहनि विषुरूपे यदि विषुरूपे अहनीद्यौः अहनि इत्यहनि द्यौरिव निवासि असीत्यसि स्वाहि मायाः माया अवसि अवसि स्वधावः रामो भद्रा इति स्वधावः भद्राते पूषन् पूषन्निह इह रातिः रातिरस्तु अस्मित्यस्तु ते वर्धन्त वर्धन्त स्वतवसः स्वतवसो महित्वना स्वतवस इति स्वतवसः महित्वना नाकम् महित्वनेति महित्वना नाकम् नाकन्तस्थुः अस्थुरुरु चक्रिरे चक्रिरे सदः सद इति सदः विष्णुर्यत् यद्धावत् आवद्वृषणम् वृषणम् मदच्युतम् मदच्युतम् वयः मदच्युतमिति मदच्युतम् अयोन सीदन् सीदन्नधि अधिबर्हिषि बर्हिषि प्रिये प्रिय इति प्रिये चित्रम् चिन्द्रमर्कम् अर्कम् गृह्णते गृह्णते तुराय पुराय मारुताय मारुताय स्वतवसे स्वतवसे भरध्वम् स्वतवस इति स्वतवसे भरध्वमिति भरध्वम् ये सहागुंसि सहागुंसि सहसा सहसा सहन्ते सहन्ते रेजते रेजते अग्ने अग्ने पृथिवी पृथिवीमखेभ्यः मखेभ्य इति मखेभ्यः विश्वे देवाः देवा विश्वे विश्वे देवाः देवा इति देवाः देवानः पृथिवी पृथिवी इमम् पृथिवी इति पृथिवी इमगुं सिद्ध्रम् सिद्ध्रमद्य अद्यति विस्पृशम् दिविस्पृशमिति दिविस्पृशम् यज्ञम् देवेषु देवेषु यच्छता यच्छतामिति यच्छता पूर्वजे पूर्वजे पितरा पूर्वजे इति पूर्वजे पितरा नव्यसीभिः नव्यसेभिर्गेर्भिः गीर्भिः कृणुध्वम्
मध्वगुं सदने सदने ऋतस्य सदने इति सदने ऋतस्येत्यृतस्य आनः नोद्या वा पृथिवी या वा पृथिवी दैव्येन या वा पृथिवी विद्या वा पृथिवी दैव्येन जनेन जनेन जातं महि महिवां वरोधम् वरूथमिति वरूथम् अग्निग्रस्तोमेन सोमेन बोधय बोधय समिधानः समिधानो अमर्त्यम् समिधान इति संविधानः अमर्त्यमित्यमर्त्यम् हव्या देवेषु देवेषु नः दधत् दधदिति दधत् हव्यवाड् हव्यवाडमर्त्यः हव्यवाडिति हव्यवाड् अमर्त्य उषिक् उषिद्धूतः दूतश्च नोहितः चनोहित इति चनोहितः अग्निर्धिया समृण्वति तृण्वति सन्नः नो भवन्तो भवन्तु वाजे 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 वाज इति वाजे वाजे विष्णोः क्रमः नमोऽसि अस्य भिमातिः अभिमातिः गायत्रम् अभिमातिहेत्यभिमाति गायत्रम् छन्दः आरोह पृथिवी पृथिवी मनो विक्रमस्व निर्भक्तः भक्तः सः भक्त इति निः भक्तः स यन्विष्मः विष्णो विष्णोः विष्णोः क्रमः नमोऽसि अस्यभिषस्तिः अभिषस्तिः त्रैष्टुभम् अभिषस्तिहेत्यभिषस्तिः त्रैष्टुभम् छन्दः आरोह रोहान्तरिक्षम् अन्तरिक्षमनो विक्रमस्व निर्भक्तः निर्भक्तः सः भक्त इति निः भक्तः स यन्विष्मः विष्णो विष्णोः विष्णोः क्रमः नमोऽसि यस्य रातीयतः रातीयतो हन्ता जागतम् जागतम् छन्दः आरोह दिवम् दिवमनो विक्रमस्व निर्भक्तः निर्भक्तः सः भक्त इति निः भक्तः यन्विष्मः विष्णो विष्णोः विष्णोः क्रमः नमोऽसि असि शत्रु यतः शत्रु यतो हन्ता शत्रु यत इति शत्रु यतः हन्तानुष्टुभम् अनुष्टुभम् छन्दः अनुष्टुभमित्यानोस्तुभम् छन्द आरोह दिशः दिशो नो विक्रमस्व निर्भक्तः निर्भक्तः सः भक्त इति निः भक्तः स यन्विष्मः विष्म इति द्विष्मः क्रन्ददग्निः अग्निस्तनयन् प्रणयन्निव द्योः योः क्षाम क्षामारेरिहत् रिहद्वीरुधः विरुधः समञ्जन् समञ्जन्निति समञ्जन् सद्यो जज्ञानः ज्ञानो विद्धः यद्धो अक्षत अक्षदा रोदसी रोदसी भानुना रोदसी इति रोदसी भानुना भाति भात्यन्तः अन्तरित्यन्तः अग्नेभ्यावर्तिन् अभ्यावर्तिन्नभि अभ्यावर्तिन्नित्यभि आवर्तिन् अभिनः आवर्तस्व तस्वायुषा आयुषा वर्चसा वर्चसा संज्ञा मेधया मेधया प्रजया
प्रजया धनेन प्रजयेति प्रजया धनेनेति धनेन अग्ने अंगिरः अंगिरः शतन्ते सन्तो स्वावृतः आवृतः सहस्रम् आवृत इत्यावृतः सहस्रं ते उपावृतः आवृत इत्युप आवृतः पोषस्य पोषेण पुनः पुनर्नः नष्टमातृधि पुनः पुनर्नः रयिमातृधि पुनरूर्जानि वर्तस्व पुनः पुनरग्ने ईशायुषेत्यायुषा पुनर्नः पाहि विश्वतः इति विश्वतः सहरय्यानि वर्तस्व तस्वाग्ने अग्ने पिन्वस्व स्वधारया धारयेति धारया विश्वप्स्रिया विश्वतः विश्वप्स्रियेति विश्वप्स्रिया विश्वतस्परि परेति परे उत्तमम् वरुण उत्तममित्युत्तमम् वरुणपाशम् अस्मदवधमम् मध्यमग्श्रथाय श्रथायेति श्रथाय तथा वयमादित्यव्रते तव नागसो अदितये श्यामेति श्याम आहार्षमन्तः ध्रुवः ध्रुवस्तिष्ठा विचाचलिरित्यविचाचलिः विशस्त्वा सर्वा वाञ्छन्त्वस्मिन् राष्ट्रमधिश्रयेति श्रया अग्रे बृहन्नुषसा मूर्ध्वः निर्जग्मिवान् तमसः निर्जग्मिवानिति जग्मिवान् तमसो ज्योतिषा अगादित्यगात् भानुनारुषता स्वङ्गः इति सो अङ्गः जातः विश्वासद्मानि मातुरस्यामुपस्थे विश्वानि उपस्थयत्युपस्थे विश्वान्यग्ने वयुनानि विद्वानिति विद्वान् येनामर्त्युषा तपसा अभिशोषुचः अन्तरस्यागुं शुक्रज्योतिरिति शुक्रज्योतिः भाहीति भाहि अन्तरग्ने मुखायै सदने स्वयिति स्वे स्वगुंहरसा तपञ्जातवेदः शिवः जातवेद इति जातवेदः शिवो भवेति भव शिवो भूत्वा मह्यमग्ने अग्नेथो सीदथो इत्यथो शिवः शिवस्त्वमिति शिवा
कृत्वा दिशः सर्वाः स्वां योनिमिह सदः सदयित्यसदः भगुंसः शुचिषद्वसुः शुचिषदिति शुचि सत् वसुरन्तरिक्षसत् अन्तरिक्षसद्धोता अन्तरिक्षसदित्यन्तरिक्ष सत् होता वेदिषत् वेदिषदतिथिः वेदिषदिति वेदि सत् अतिथिर्दुरोणसत् दुरोणसदिति दुरोण सत् वृषद्वरसत् वृषदिति सत् वरसदृतसत् वरसदिति वर सत् ऋतसद्व्योमसत् ऋतसदित्यृत सत् व्योमसदब्जाः व्योमसदिति व्योम सत् अब्जा गोजाः अब्जा इत्यब्जाः गोजा इति गोगाः उपजा अद्रिजाः रजा इत्यृतजाः अद्रिजाऋतम् अद्रिजा इत्यद्रिजाः ऋतं बृहत् बृहदिति बृहत् संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्त्वद्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् ऊष्णोहस्ताभ्याम् प्रतिगृह्णामि राजा त्वा वरुणो नयतु देवि दक्षिणेऽग्नये हिरण्यम् तेनामृतत्वमस्याम् वयोदात्रे मयो मह्यमस्तु प्रतिग्रहीत्रे कयिदम् कस्मादात् कामः कामाय कामो दाता कामः प्रतिग्रहीता कामगुं समुद्रमाविश कामेन त्वा प्रतिगृह्णामि कामैतत्ते एषा ते कामदक्षिणा उत्तानस्त्वाङ्गीरसः प्रतिगृह्णातु सोमाय वासः रुद्राय गाम् वरुणायाश्वम् प्रजापतये पुरुषम् मनवे तल्पम् त्वष्ट्रेजाम् ऊष्णेविम् निर्ऋत्या अश्वतरगर्दभौ हिमवतो हस्तिनम् गन्धर्वाप्सराभ्यः स्वकलङ्करणे विश्वेभ्यो देवेभ्यो धान्यम् वाचेन्नम् ब्रह्मणवोदनम् समुद्रायापः उत्तानायाङ्गीरसायाणः वैश्वानराय रथम् वैश्वानरः प्रत्रथानाकमारुहत् दिवः पृष्ठम् बन्धमानः सुमन्वभिः सपोर्भवज्जनयज्जन्तवेधनम् समानमज्मा परियाति जागृभिः राजा त्वा वरुणो नयतु देवि दक्षिणे वैश्वानराय रथम् तेनामृतत्वमस्याम्
अयो धात्रे अयो मह्यमस्तु प्रतिग्रहीत्रे क इदं कस्मादात् कामः कामाय कामो धाता कामः प्रतिग्रहीता कामदो समुद्रमाविश कामेन त्वा प्रतिगृह्णामि कामैतत्ते एषा ते कामदक्षिणा उत्तानस्त्वाङ्गीरसः प्रतिगृह्णातु संयोरामहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 कान्ताय कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।